దీపారాధనకి రెండు రూపాయలకి నమస్కారం చేస్తున్నామా అక్కడ కూడా రాజే
राजराजेश्वरी श्री परात्परी जय हो माता श्री अनसूया राजराजेश्वरी श्री परात्परी जय हो माता श्री अनसूया राजराजेश्वरी श्री परात्परी जय हो నాన్నగారికి పొడుగు కొట్టే జయ హో మాతా శ్రీ అనసూయ రాజరాజేశ్వరి శ్రీ పరాత్పరి ఇచ్చేయండి అదే రాజరాజేశ్వరి శ్రీ పరాత్పరి కింద కొంచెం వెడల్పు श्री अनसूय राजराजेश्वरी श्री परात्परी माता श्री अनसूय राजराजेश्वरी श्री परात्परी माता श्री अनसूय राजराजेश्वरी श्री ఒక్క నిమిషం పట్టుకో వాడికెళ్ళు తల తీసి పట్టుకో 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 కింద కూర్చోగలవా श्री परमेश्वर प्रीत्यर्थम
सुखाख्या सुखे शुभे मुहूर्ते श्री महाविष्णुनाथया प्रवर्तमानस्य अद्य ब्रह्मणः देवरात्रे वेदोराहते देवस्तवं मन्त्रैकदेवे प्रथमवादे जिगोद्दीपे सर्ववर्षे सर्वखण्डे निरोहदक्षिणे भागे श्रीशैलश्रीशान्तिप्रदेशे कृष्णानावेद्य वृक्षप्रदेशे अक्कवणी महाविष्णुक्षेत्रे आगे स्मरस्मानसहित असूया महादेव्याः सन्निधौ अस्मिन् वर्तमानां व्यवहारिक शान्तमानः मुखवादिचक्षुवत्सराणां मध्ये तस्य श्री विश्वावसुनां संवत्सरे उत्तरायणे ततः चैत्रमासे वैशाखमासे शुक्लपक्षे चतुर्थ्यां वासरः बृहस्पतिवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्म देवन्द्रविशेषणविशिष्टायां शुभदिशो इमान् श्रीमतः गोत्रः नामधेयः गौतमसुगोत्रोद्भवत्या लक्ष्मीनरसिंहा शम्भनाधेयस्य समवत्याः शेषुनाम्नीम् इदमानस्य सहकुटुम्बस्य श्रीवत्सगोत्रोद्भवस्य ब्रह्माण्डप्रवीन्द्रनामधेयस्य समवत्याः वैदेहीनाम्नीम् इदमानस्य सहकुटुम्बस्य हरितसगोत्रोद्भवस्य श्यामप्रसादनामधेयस्य समवत्याः रानीनाम्नीम् इदमानस्य सहकुटुम्बस्य मातृश्री गोत्रोद्भवस्य सुब्बलक्ष्मीनाम्नी यजमानस्य सहकुटुम्बस्य श्रीवत्सगोत्रोद्भवस्य सुब्बलक्ष्मीनाम्नी यजमानस्य सहकुटुम्बस्य प्रणवश्रीगोत्रोद्भवस्य वेङ्कटशिवमल्लिकार्जुननामधेयस्य समवत्याः धनलक्ष्मीनाम्नी यजमानस्य सहकुटुम्बस्य आयुष्याभिवृद्ध्यर्थं अभयाभिवृद्ध्यर्थं धर्मार्थकान्यमोक्षचतुर्विधफलप्रदार्थं श्री नागेश्वरदेवतान्वया महादेवी अनुग्रहप्रसादत्यर्थं कल्याणमः नागेश्वरदेवतान्वया महादेवी कल्याणमहोत्सवान्वितः नागेश्वरदेवतान्वया महादेवी श्रीशोपरिधाय ध्यान आवाहनादि षोडशोपचारपूजान्तिकविषये चित्रलक्षणदृष्टिमीभूति हरिमेन्द्रदृष्टिकृत्यनमः तदङ्गकलशानाथलिङ्गदृष्ट्ये कलशे लक्षमत्रपस्ताक्षदैरभ्यर्चा कलशे लक्षमत्रपस्ताक्षदैरभ्यर्चा हस्तेनाथाज्ञा कलशत्यमध्येष्टः मूले तत्र स्थितोत्रमध्यमात्मनाः सुक्षोतथा ग्रासर्वेदद्दीपावसुन्धरा ऋग्वेदोषे ऋग्वेदस्तामवेदोऽप्यथर्वणः अङ्गैः सहितास्त्रवेदविधां भुवनाश्रिताः कलशेतेषु भवति वेदविशिष्टे उक्थैः यज्ञेषु वर्तते आभोगायजमोदर्मं विश्वाभूतान्यावः प्राणानावः पशवावः विराडापस्मराडापश्छन्दापस्यावो जिगो देगुष्टावो देगुष्टापस्तत्यमापस्तर्वा देवताः भूभूर्भुवस्तवरामहो गंगे जयमुने कृष्णे गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु कावेरी तुङ्गभद्रा च कृष्णे गाजगोपिनी भागीरथी वृक्षादास्पजङ्गास्पकीर्तनाः आयान्तु दुर्दक्षयकानगणाः कलशोदकेन पूजाद्रव्यानि सम्प्रोक्ष्य पूजाद्रव्यानि सम्प्रोक्ष्य देवम् आत्मानं च सम्प्रोक्ष्य पुष्पादिष्टं नमस्कारं दिष्टं ध्यानम् ओम ययाशक्त्या ब्रह्मकमलनयनः फालनयनः जगत्सृष्टं पातुं प्रलयमुपनेतुं च पुरुषाः यया ज्ञातं विश्वं वसति कुलेस्यां जगदिदम् अनाद्याद्यां देवी मुकुलितकरस्थामभेदाम् ओम नागेन्द्रहाराय त्रिलोचनाय पुष्पाण्यराधाय महेश्वराय नित्याय सिद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय नागेश्वरदेवनभूया महादेव्यै नमः ध्यायामि ओम हिरण्यवर्णां करणीं सुवर्णवदनसदां चन्द्रां हिरण्मयीं लक्ष्मीं यादवेदो ममावः ओम असनीते पुनरस्मात्चक्षुः प्राणहिनो ते हितं ज्योत्पस्ये वसोक्यमक्षरं कमलपदे मदयान् स्वस्ति अमृतं मे प्राणा अमृतमापः प्राणान् यथेथा स्थानमुपक्वैते नागेश्वरदेवतानुसूया महादेव्यै नमः आवाहयामि ओम तां महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं निन्दे कामस्त्वं पुरुषाः
श्रीनागेश्वरदेवसूया महादेव्यै नमो नमः अमरत्नखचितहेमसिंहासनाख्ये पुष्पाणि समर्पयामि अश्वभूतमानथमत्यां हस्तनादप्रबोधिनी श्रियं देवीमुपक्वये श्रीर्मादेवी दुष्टा नागेश्वरदेवसूया महादेव्यै नमो नमः आदयोः राज्यं समर्पयामि ओम कांसो स्फुटान् हिरण्यप्राकारान् मात्रान् कुलन्तीं तृप्तान् तर्पयन्तीं तन्मे स्फुटान् पद्मात्मान् तामिहोपक्वये स्वयं नागेश्वरदेवसूया महादेव्यै नमो नमः हस्तयोः अर्घ्यं समर्पयामि ओम चन्द्रान् प्रभातान् यशसां कुलन्तीं स्वयं लोके देवदुष्टामुदारान् तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणश्च दात्रां रमे श्रीनागेश्वरदेवसूया महादेव्यै नमो नमः मुखे दुःखा आचमनीयं समर्पयामि ओम अश्वभूतमानथमत्यां हस्तनादप्रबोधिनी श्रियं देवीमुपक्वये श्रीर्मादेवी दुष्टा नागेश्वरदेवसूया महादेव्यै नमो नमः शुद्धोदकस्नानं आपोषिष्ठामयोपस्नान ऊर्जेतदात्मा महेरना यतिक्षते योगश्चरतमादसस्तस्य भागे तेरनः विशदीरवमात्रः तस्मारङ्गमामो यश्चक्षया यदुथा आपोजने छात्मनः नागेश्वरदेवसूया महादेव्यै नमो नमः शुद्धोदकस्नानं समर्पयामि स्नानान्तरं शुद्ध आचमनीयं समर्पयामि ओम उपैतमान्यवसखकीर्तिश्चमनाथः प्रातर्भूतोऽस्मिन् कीर्तिमर्घ्यं ददातु मे उपैतमान्यवसखकीर्तिश्चमनाथः प्रातर्भूतोऽस्मिन् कीर्तिमर्घ्यं ददातु मे योगं वस्त्राणि वदामथाख्यो योगोच्छिष्टान्तमोहस्ताः अवातरतमरुतान् निष्पत्त्येनमित्वामर्णासुदेशे श्रीनागेश्वरदेवसूया महादेव्यै नमो नमः पञ्चकसहितं वस्त्रयुक्तं समर्पयामि ओम यज्ञोपवीतं परमं पवित्रं प्रजापतिं सहजं पुरस्तादु आयुष्यमग्रें प्रथमं च शुभ्रं यज्ञोपवीतं परमस्तु देवः शक्तिपादानां ज्येष्ठामलक्ष्मीर्नाशयाम्यः अभूतमसमर्थ्यं च सर्वात्मन्नतमेन्द्रहात् नागेश्वरदेवसूया महादेव्यै नमो नमः उपवीतार्थे पुष्पाणि समर्पयामि अक्षतानि समर्पयामि ओम गन्धद्वारान्तराथर्षान्यत्यपस्ताङ्करेशिनीं ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियं नागेश्वरदेवसूया महादेव्यै नमो नमः कर्णं श्रीगन्धान् धारयामि दिव्यश्रीचन्द्रपुष्पं समर्पयामि ओम मनसः काममापूतं वाचस्पत्यमशीमहि वसूनागो लोकमन्नस्तमयश्रीश्वैराण्यशः नागेश्वरदेवसूया महादेव्यै नमो नमः अलङ्करणार्थे आभरणार्थे पुष्पाणि समर्पयामि हरिद्राकुङ्कुमां समर्पयामि ओम कर्दमेन प्रदाभूता मयिसम्भवकर्दमा स्वयं वासयने कले मातरं पद्ममालिनी अथ पुष्पैः पूजयामि ओम ऐं क्लीं ह्रीं श्रीं ओम श्री अनसूयायै नमः ओम जगन्मात्रे नमः ओम केवलायै नमः ओम सकलाङ्गे नमः ओम नन्द्यायै नमः ओम नागेश्वरज्ञै नमः ओम साध्यै नमः ओम मृत्यै नमः ओम वत्सलायै नमः ओम मन्नवाङ्गयदायै नमः ओम मायायै नमः ओम महितायै नमः ओम ललिताकृतये नमः ओम ब्रह्माण्डपालन्ये नमः ओम ब्राह्म्यै नमः ओम ब्रह्मण्यायै नमः ओम ब्रह्मरूपिण्यै नमः ओम रङ्गाम्बिकासुतायै नमः ओम रम्यायै नमः ओम राजराजेश्वर्यै नमः ओम क्षणायै नमः ओम चिदानन्दायै नमः ओम चिदाकारायै नमः ओम चिद्वेद्यायै नमः ओम अर्कपरिस्थितायै नमः ओम काकलाङ्ग्यै नमः ओम कालघ्ने नमः ओम पुराण्ये नमः ओम पुण्यदर्शनायै नमः ओम अग्निगर्भायै नमः ओम आर्तिभारघ्ने नमः ओम गम्यायै नमः ओम अगम्यायै नमः ओम श्रीस्तुतायै नमः ओम श्रीस्तुतिदायै नमः
ओम सरस्वती नमः ओम जगद्धात्रिये नमः ओम भर्त्रिये नमः ओम हंत्रिये नमः ओम शिवेक्षणाय नमः ओम हृद्याय नमः ओम उदारहृदयाय नमः ओम सदयाय नमः ओम जगदीश्वर्ये नमः ओम लक्ष्म्यै नमः ओम लालनालोलाय नमः ओम बालाय नमः ओम श्रीलाय नमः ओम निश्चलाय नमः ओम महोदर्ये नमः ओम महाशक्त्यै नमः ओम माधव्ये नमः ओम महोदयाय नमः ओम दुर्गाय नमः ओम दुर्गाचारित्राय नमः ओम दुष्टघ्ने नमः ओम दोष्यारण्ये नमः ओम धीराय नमः ओम गभीराय नमः ओम गंभीरवचनाय नमः ओम अपारशक्तिदाय नमः ओम गुणातीताय नमः ओम गुणाधाराय नमः ओम कांतिदाय नमः ओम शांतरूपिण्ये नमः ओम सर्वस्थिताय नमः ओम सर्वदृश्याय नमः ओम सकलाय नमः ओम सर्वभाविताय नमः ओम प्रेमार्द्राय नमः ओम प्रेमरूपाय नमः ओम प्रियाम्बाय नमः ओम प्रियभक्तृकाय नमः ओम प्रेमविषजन्ये नमः ओम प्रेष्ठाय नमः ओम प्रेमदाय नमः ओम प्रियपुत्रकाय नमः ओम श्री अन्नपूर्णाय नमः ओम जगत्पूर्णाय नमः ओम पूर्णचंद्रामणाय नमः ओम श्री शिवाय नमः ओम सुधापूर्णाय नमः ओम सुवर्णाभाय नमः ओम वशिन्ये नमः ओम यशस्विन्ये नमः ओम अभिषेकप्रियाय नमः ओम आद्याय नमः ओम प्रसन्नाय नमः ओम भर्तृदेव्ये नमः ओम प्रशान्ताय नमः ओम परमश्रीत्याय नमः ओम परमाय नमः ओम परात्पराय नमः ओम स्थितिश्रीमन्तकलिताय नमः ओम शुद्धाय नमः ओम बुद्धाय नमः ओम सुभाषिन्ये नमः ओम विश्वसम्मोहिन्ये नमः ओम विद्याय नमः ओम विशिष्टाय नमः ओम विश्वरूपिण्ये नमः ओम बाधाप्रियाय नमः ओम अनराश्यष्टाय नमः ओम गदाधीष्टाय नमः ओम अहिचुम्बिताय नमः ओम अपूर्वचारित्राय नमः ओम आज्ञेयाय नमः ओम विचित्राय नमः ओम विश्ववन्दिताय नमः ओम ऐं क्लीं ह्रीं श्रीं ओम श्री अनसूया महादेव्यै नमः ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम श्री महालक्ष्मी नमः ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम श्री महालक्ष्मी नमः ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम श्री महालक्ष्मी नमः ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम श्री महालक्ष्मी नमः ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम श्री महालक्ष्मी नमः ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम श्री महालक्ष्मी नमः ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम श्री महालक्ष्मी नमः ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम श्री महालक्ष्मी नमः ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम श्री महालक्ष्मी नमः ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम श्री महालक्ष्मी नमः ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम श्री महालक्ष्मी नमः श्री नागेश्वरदेवतया महादेव्यै नमः आयुध परमपत्रपुष्पाक्षतानि समर्पयामि धूपम् संतस्निग्धानि चिक्लीतवसने गृहे नितदेवीं मातरं स्वयं वासेन गृहे वनस्पत्यभवेत्केतनानागन्धैः स्तुतयतः आग्रयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्
ओम धूर्पधूर्पधूर्पधूर्पदयो अस्मान् धूर्पधृतं धूर्पयं वयं धूर्पामः आगेश्वरसेनासुया महादेव्यै नमो नमः धूपमाघ्रापयामि आर्द्रां पुष्करणीं पुष्टिभवत्नां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो नमामः यस्मिन् पिङ्गलां रत्नमालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो नमामः आगे प्रसन्नतया महादेव्यै नमो नमः नैवेद्यं ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो नः प्रचोदयात् सत्यं कल्पयामि प्रसिद्धानि अमृतमस्तमतमस्तमसि आगे प्रसन्नतया महादेव्यै नमो नमः अवताराभ्य कवलिकवतीं समाः नारिकेलफलदेक अमृतफलानिवेदयामि अमृतफलानिवेदयामि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम ज्ञानाय स्वाहा ओम उदानाय स्वाहा ओम ब्रह्मणे स्वाहा ओम मध्यमध्यलोकानि समर्पयामि अमृताविधानमसि उत्तरामृतं समर्पयामि हस्तो प्रक्षालयामि पादौ प्रक्षालयामि मुखे शुद्धा आचमनीयं समर्पयामि आगेश्वरसेनासुया महादेव्यै नमो नमः ताम्बूलम् ओम ताम् आवहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं नामो दास्योऽस्मान् विद्येयं पुरुषानहम् पूगीफलेषु कर्पूरयत्नागवल्लेदलेव्युतं मुक्तादुर्मसमायुक्तं ताम्बूलं प्रतिगच्छताम् आगेश्वरसेनासुया महादेव्यै नमो नमः ताम्बूलं समर्पयामि ताम्बूलचरणान्तरे शुद्धा आचमनीयं समर्पयामि नीराजनम् लक्ष्मी
महंती कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजे मम्बां जगदीश्वरीं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोस्तुते जगदम्बायै च विद्महे नागेशवत्यै च धीमहि तन्नो अनसूयाः प्रचोदयात् नागेश्वराय विद्महे अनसूयेश्वराय धीमहि तन्नो जगत्पिता प्रचोदयात् नागेश्वरसूयानहादेव्यै नमो नमः वेदोक्तसमर्पदित्यमन्त्रपुष्पाञ्जलिं समर्पयामि आत्मप्रदक्षिणनमस्कारान् समर्पयामि यानि कानि च पापानि जन्मान्तरगतानि च तानि तानि प्रदक्ष्यं तत्प्रदक्षिणपदे पापोऽहं पापकर्माहं पापात्मा पापसंहरि प्राहितां निर्वयाते शरणागमवत्सल अन्यथा शरणाश्चत्वमेव शरणं मम अस्मात्कारुण्यभावेन रक्षरक्षमहेश्वरि परमेश्वरा परमेश्वरि नागेश्वरसहितासूयानहादेव्यै नमो नमः आत्मप्रदक्षिणनमस्कारान् समर्पयामि सोमो वा एतस्य राज्यमादत्ते यो राजा सत्पाद्यो वासो मे नेतते देवसुवा नेतानि हरिपुरुषभक्त्यां वीदयामि ॐ आशास्ते निमितमानोऽसौ आयुराशास्ते सुप्रजास्त्वाशास्ते सदातमस्यानाशास्ते उत्तरान्तेन यज्ञानाशास्ते भूयो हरिष्करननाशास्ते दिव्यङ्घानाशास्ते विश्वप्रियनाशास्ते यदनेन हरिशाशास्ते तदस्यात् तदर्थ्यात् तदस्मै देवादासत्तां तदग्निर्देवो देवेभ्यो वृते वयमग्नेर्वादशाः इष्टं च वीतं च उभे च नोऽद्यावा पृथिवी अवमः सत्पादाम् इह अतिर्वामस्येतं च नमो देवेभ्यः नागेश्वरसहितानसूयामहादेव्यै नमो नमः चित्रदानाभ्यां वेदयामि दर्शयामि केतनास्थापयामि अस्मानारोहयामि गजानारोहयामि समस्त राजोपचार भक्त्योपचार सत्योपचार मंत्रोपचार वेदोपचार शास्त्रोपचार समर्पयामि यस्य स्मृत्याचरणोक्ते नवस्पूजाक्रियादिषु न्यूनं सम्पूर्णराज्ञासुद्योगं जगमच्छिकं मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वर परमेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तुते अनेन ध्यान आवाहनादि षोडशोपचारपूजया भगवान् सर्वात्मकः सर्वं श्री नागेश्वरसहितानसूयामहादेवी सुप्रीमास्तु प्रसन्नावता भवतु दिव्यचरणारविन्दार्पणमस्तु నీళ్ళు వదిలి పెట్టేసి అక్షంతలు అమ్మవారి దగ్గర నాన్నగారి దగ్గర పాదాల దగ్గర వదిలి పెట్టండి శివుడు ధరించిన మాతృరూపమిది చిన్మయి గౌరీ భవాని దాల్చిన పితృరూపమిది మహాదేవుని శివుడు శివుడు ధరించిన మాతృరూపమిది చిన్మయి గౌరీ దాచిన పితృరూపమిది మహాదేవుని శివుడు చిన్మయి గౌరీ శివ పార్వతులుగా గోచరించినది శివుడు కరుడే కట్టెదుట శివ